कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्वी तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्वी तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्वी तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्वी तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्वी तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते
कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते
कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते
कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते
कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते
कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते
कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते
कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते कार्तवीर्यार्जुनाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते
अजाबाहु सहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च